नमो नमः। स्नातकोत्तर संस्कृत पाठ्यक्रमे भवन्तः सर्वे स्वागतम्। अद्य वयं स्नातकोत्तर प्रथमवर्षस्य पाठ्यक्रमान्तर्गत PSK 104 इत्यस्य पुस्तकस्य यूनिट 1 इत्यस्य संस्कृतवाङ्मये गद्यकाव्यस्य उत्पत्ति परिचयं च पठामः। अहमस्मि जनार्दन भोई, सहायक आचार्य संस्कृत विभागे ओडिशा राज्य मुक्त विश्वविद्यालये। तर्हि अद्य प्रथमसत्रे वयं संस्कृतवाङ्मये गद्यकाव्यस्य उद्भवः इति विषयं किञ्चित् ज्ञास्यामः। भवन्तः सर्वे जानन्ति यत् संस्कृतवाङ्मये भारतीय बौद्धिक परम्परायां भाषायाः महत्त्वपूर्णं वर्तते। परिष्कृता परिमार्जिता व्याकरणसम्मत भाषा यथावत् अर्थनिबन्धिनी भवति इति नियमः जगत् प्रसिद्धः। परिष्कृता भाषा संस्कृतं तत्त्वभुवस्सु कथावादः समुत्पत्ति कृतवती, येन तर्कसम्मतं परम्परायाः आविर्भावः जातः। तर्कसम्मत परम्परायाः भारतीय ज्ञानपरम्परायां वाक्यसाहित्यरूपेण विकासः दरीदृश्यते। वाङ्मयम् उभयथा शास्त्रं काव्यं च। शास्त्रमपि द्विधा विभज्यते, औपौरुषेयं पौरुषेयं च। औपौरुषेयं येन श्रुतिः सा च मन्त्रब्राह्मणी ऋक् यजुः सामवेदस्त्रयी। पुनश्च काव्यं प्रथमतः द्विधा विभज्यते, दृश्यं च श्रव्यं च इति। दृश्यकाव्यं तादृशं भवति यत् नेत्राभ्यां द्रष्टुं शक्यते, यथा नाटकं प्रहसनम् इत्यादि। श्रव्यकाव्यं तु तादृशं यत् श्रोतुं शक्यते, यथा काव्यपाठः काव्यश्रवणं वा। तदेव काव्यश्रवणं पुनः त्रिधा विभज्यते, गद्य पद्यं चम्पू इति। प्राचीनाचार्यैः गद्यकाव्यस्य द्वौ भेदौ प्रदर्शितौ, कथा च आख्यायिका चेति प्रसिद्धम्। अग्निपुराणकारेण गद्यकाव्यस्य पञ्चभेदाः परिगणिताः। गद्यकाव्यभेदानां विस्तृतं विवेचनम् अम्बिकादत्तव्यासेन गद्यकाव्यमीमांसायां लिखितम्। गद्यकाव्यस्य वैशिष्ट्यम्। संस्कृतेन पद्यकाव्यरचना न तादृशी कष्टसाध्या यथा गद्यकाव्यरचना। सुन्दर शब्दसंयोजनेन कश्चित् काल्पनिकवस्तुनः वास्तविककथायाः वा रुचिपूर्णरीत्या उपस्थापनं गद्यकाव्यसृष्टायाः वैशिष्ट्यम्। गद्यकाव्यरचना कवेः कवित्वं दर्शयति, अतः उक्तं गद्यं कवीनां निकषं वदन्ति। संस्कृतभाषायां गद्यकाव्यस्य अन्यमेकं वैशिष्ट्यं भवति लघुता। संस्कृतगद्यकाव्यस्य प्राणस्वरूपं भवति समासः। समासेन परिमितशब्दैः अनेकाः विषयाः प्रकटिताः भवन्ति। समासबहुलत्वात् ओजगुणस्य प्राधान्यं वर्तते, अतः उच्यते ओजसमासभूयस्त्वम् एतद् गद्यस्य जीवितम्। आचार्य विश्वनाथेन साहित्यदर्पणे गद्यकाव्यस्य लक्षणम् एवम् उक्तं, गद्यं पद्यं च काव्यम् इति द्विधम्। तत्र पद्यं छन्दोबद्धं, गद्यं तदभावः। अर्थात् गद्ये तच्छन्दस्य अभावः इति दृश्यते। पुनश्च गद्यस्य यद्भेदं कथा आख्यायिकायोः मध्ये पार्थक्यं किम्? अमरकोशकारः अमरसिंहः कथा आख्यायिकायोर्मध्ये पार्थक्यं प्रदर्शयति। आख्यायिको उपलब्धार्थ प्रबंध कल्पना कथा इति। यत्र कथावस्तुनः सत्यता विद्यते सा आख्यायिका, यथा हर्षचरितं। काल्पनिक कथावस्तुनः उपरि पर्यवसिता सा कथा इति, यथा कादम्बरी। अग्निपुराणे अपि कथा आख्यायिकोर्मध्ये प्रभेदं दर्शयति, यथा कर्तृवंशप्रशंसा स्यात् यत्र गद्येन विस्तरात्। कन्याहरणं संग्राम विप्रलम्भः विपत्तयः भवन्ति, यत्र विप्राश्च रीतिवृत्ति प्रवृत्तयः। उच्छ्वासश्च परिच्छेदो यत्र सा चूर्णिकात्तराः इति अग्निपुराणम्। कथाकाव्ये शृङ्गाररसप्रधान कथावस्तुनः वर्णना गद्येन भवति। कथाकाव्यं रसयुक्तं कथावस्तुनः गद्येन विनिर्मितं। कुत्रचित् वा आर्या वक्र अपवक्र छन्दैः श्लोकाः दृश्यन्ते। कथायाः प्रारम्भे पद्येन देवस्तुतिः, खलनिन्दा, सज्जन प्रशंसा च सन्ति। पुनश्च गद्यकाव्यस्य
एतत् उत्पत्तिः वैदिकवाङ्मये अपि दृश्यते। वैदिकवाङ्मये अस्य उत्पत्तिः सर्वप्रथमं कृष्णयजुर्वेदस्य तैत्तरीयसंहितायां मैत्रायणी प्रभृति संहितासु गद्यस्य व्यवहारः दृश्यते। अस्य वेदस्य एकषष्ठांश गद्येनैव विरचितः। वैदिककालात् आरभ्य संस्कृतगद्यशैल्या विकासधाराः प्रतिष्ठिता, परन्तु परवर्ती समये वैयाकरणैः, साहित्यकारैः, कविभिश्च विकासः क्रियते। लौकिकसाहित्यस्य परिप्रकाशः सुबन्धुना क्रियते। अनन्तरम् अन्ये बाणभट्टः, दण्डी, धनपालः, वादिवसिंहः, वामनभट्टः, विश्वेश्वरपाण्डेय, सोढ्ढलहदेव, अम्बिकादत्तव्यासञ्च प्रमुखाः आसन्। अस्मिन् पाठ्यक्रमे यूनिट 1 मध्ये वयं बाणभट्टस्य परिचयः जानीमः। एवं च तत्र बाणभट्टस्य केचन कृतयः सन्ति, तस्य विषये चर्चां कुर्मः। हर्षचरिते बाणः स्वजन्मस्थानं प्रीतिकुटः इति उल्लिखितं। बिहारप्रदेशे सोननद्याः समीपे अस्मिन् स्थाने केवलं ब्राह्मणजनाः न्यवसत्। अतो अस्य स्थानस्य अन्यनामः ब्राह्मणाधिवासः इति। जीवनस्य उत्तरभागे सः बिहारप्रदेशात् कन्नौज प्रदेशं प्रति गत्वा हर्षवर्धनस्य आश्रितो अभवत्। यद्यपि गद्यसम्राट् रूपेण महाकवि बाणः प्रसिद्धः, तथापि दृश्यकाव्यं गीतिकाव्यक्षेत्रे अपि तस्य अवदानम् अतुलनीयम्। तस्य सर्वासु रचनासु हर्षचरितं, कादम्बरी च विश्वप्रसिद्धौ। चण्डीशतकं नाम्ना गीतिकाव्यम् एकं, पार्वतीपरिणयं, मुकुटताडितं चेति नाटकद्वयं च विरचितवान्। तर्हि कादम्बरी, महाकवि बाणभट्टस्य कादम्बरी कथा विश्वप्रसिद्धः। संस्कृतगद्यकाव्यजगति सर्वश्रेष्ठ गद्यकाव्यं भवति कादम्बरी। कथाकाव्यरूपेण सुप्रसिद्धो ग्रन्थः महाकवि सर्वोत्तमरचना। महाकवेः सर्वोत्तमरचना, तस्य प्रतिभायाः निदर्शनं भवति। ग्रन्थे ओजस्विनी भाषा, दीर्घवर्णना, पाञ्चालीरीतिः, उद्भटकल्पना, विभिन्नालङ्काराणां प्रयोगः कवेः प्रतिभां प्रदर्शयति। कादम्बर्याः उत्तरभागं तस्य पुत्रः विरचितवान्, यत् तस्मिन् समये बाणः परलोकं गतवान् आसीत्। कादम्बरी रसभरेण समस्त एव, मत्तो न किञ्चिदपि चेतयते जने अयम्। पुनः कादम्बरी विषये इदमुच्यते, कादम्बरी रसज्ञाय आहारोऽपि न रोचते इति अस्माभिः प्रथम यूनिट मध्ये दर्शितं। धन्यवादः।